नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमृगवराभीतिहस्तं प्रसन्नं पद्मासीनं समं तास्तुतिममरगणे व्याघ्रकीर्तिं वशाना विश्वाद्यं विश्ववन्धं निखिलभयहरं पंचवक्त्रं त्रिनेत्रं श्री भगवते सांब सदाशिवाय नमो नमः। भगवान् श्रीचरणारविन्दे मंत्रपुष्पाञ्जलिं समर्पयामि। पया पृथिव्यां पयोखदिखु पयो दिव्यन्तरिक्षे पयोधाः पयस्वतिः प्रदिशः शन्तुमयं महाहरिः ओम। पञ्चनद्यः सरस्वतीमपि यन्ति सस्रोतसः देशो पञ्चदेशो देशे भवत्सरितः पञ्चामृतं मया नीतं पयोदति घृतं मधु शर्करा च समायुक्तं स्नानार्थं प्रतिगृह्यता। श्री भगवते सांब सदाशिवाय नमो नमः। पयस्नानं समर्पयामि। यं ब्रह्मा वरुणेन्दुरुद्रमरुतास्तुवन्ति देव्यस्तवे वेदेशाङ्गपदकमोपनिषदे गायन्ति यं शामगा ध्यानां वस्तित तद्गतेन मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदुषुरासुरगणा देवाय तस्मै नमः देवाय तस्मै नमः। सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तापत्रयविनाशाय श्रीकृष्णाय वयं नमः।